ओम श्री गणेशाय नमः। अथ श्री सूर्याष्टकम्। प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणाम् प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणम्। गतो मैत्र्यं पृथिवी सुरकुलपतेर्यश्च तमः। नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं। त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये। निधानं यस्यायं कुरुत इति धाम्नामधिपति। नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं। मृगाङ्के मूर्तित्वं ह्यमरगणभरताकृत इति। नृणां वर्त्मात्मात्मो क्षीणितविदुषां यश्च यजतां। क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं। नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं। दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं। विभागो येनायं निखिलमहसा दीपयति तान्। स्वयं शुद्धं संविन्निरतिशयमानन्दमजरम्। नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं। वृषात् पञ्चस्त्वेत्योढयति दिनमानन्दगमनस्। तथा वृद्धिं रात्रेः प्रकटयति कीटा जवगतिः। तुले मेषे यातो रचयति समानं दिननिशम्। नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं। वहन्ते यं यश्वा अरुणविनियुक्ताः प्रमुदितास्त्रयीरूपं साक्षात् ददति च रथं मुक्तिसदनं। न जीवानां यं वै विषयति मनोवागवसरो। नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं। तथा ब्रह्मा नित्यं मुनिजनयुतायस्य पुरतश्चलन्ते नृत्यन्तो युतमुत्तरसेनानुगुणितं। निबध्नन्ति नागारथमपि च नागायुतबला। नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं। प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे। तथा सायं विष्णुं जगति हितकारी सुखकरं। सदा तेजोराशिं त्रिविधमथ पापगशमनम्। नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं। मतं शास्त्राणां यत्तदनु रघुनाथेन रचितं। शुभं चुङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं। त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमान्। चतुर्वर्ग प्राप्तौ प्रभवति सदा तस्य विजयम्। प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणाम् प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणम्। गतो मैत्र्यं पृथिवी सुरकुलपतेर्यश्च तमः। नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं। त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये। निधानं यस्यायं कुरुत इति धाम्नामधिपति। नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं।
मृगाङ्के मूर्तित्वं ह्यमरगणभरताकृत इति नृणां वर्त्मात्मात्मोक्षिणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविन्निरतिशयमानन्दमजरं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात् पञ्चस्त्वेत्योढयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटा जवगतिः तुले मेषे यातो रचयति समानं दिननिशं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ते यं यश्वा अरुणविनियुक्ताः प्रमुदितास्त्रयीरूपं साक्षात् ददति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनोवागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुतायस्य पुरतश्चलन्ते नृत्यन्तो युतमुत्तरसेनानुगुणितं निबध्रन्ति नागारथमपि च नागायुतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविधमथ पापगशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां यत्तदनु रघुनाथेन रचितं शुभं चुङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमान् चतुर्वर्ग प्राप्तौ प्रभवति सदा तस्य विजयं प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणं गतो मैत्र्यं पृथिवीसुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं ह्यमरगणभरताकृत इति नृणां वर्त्मात्मात्मोक्षिणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविन्निरतिशयमानन्दमजरं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं
वृषात् पञ्चस्त्वेत्योढयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटा जवगतिः तुले मेषे यातो रचयति समानं दिननिशाम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ते यं यश्वा अरुणविनियुक्ताः प्रमुदितास्त्रयीरूपं साक्षात् ददति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनोवागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुतायस्य पुरतश्चलन्ते नृत्यन्तो युतमुत्तरसेनानुगुणितं निबध्नन्ति नागारथमपि च नागायुतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविधमथ पापगशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां यत्तदनु रघुनाथेन रचितं शुभं चुङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमान् चतुर्वर्ग प्राप्तौ प्रभवति सदा तस्य विजयं प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणं गतो मैत्र्यं पृथिवीसुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं ह्यमरगण भरताकृत इति नृणां वर्त्मात्मात्मोक्षिणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविन्निरतिशयमानन्दमजरं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात् पञ्चस्त्वेत्योढयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटा जवगतिः तुले मेषे यातो रचयति समानं दिननिशाम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ते यं यश्वा अरुणविनियुक्ताः प्रमुदितास्त्रयीरूपं साक्षात् ददति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनोवागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुतायस्य पुरतश्चलन्ते
चलन्ते नृत्यन्तो युतमुत्तरसेनानुगुणितम् निबध्रन्ति नागारथमपि च नागायुतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविधमथ पापगशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां यत्तदनु रघुनाथेन रचितं शुभं चुङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमान् चतुर्वर्गप्राप्तौ प्रभवति सदा तस्य विजयं प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणं गतो मैत्र्यं पृथिवीसुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं ह्यमरगणभरताकृत इति नृणां वर्त्मात्मात्मो क्षीणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविन्निरतिशयमानन्दमजरं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात् पञ्चस्त्वेत्योढयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटा जवगतिः तुले मेषे यातो रचयति समानं दिननिशं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ते यं यश्वा अरुणविनियुक्ताः प्रमुदितास्त्रयीरूपं साक्षात् ददति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनोवागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मानित्यं मुनिजनयुता यस्य पुरतश्चलन्ते नृत्यन्तो युतमुत्तरसेनानुगुणितं निबध्रन्ति नागारथमपि च नागायुतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविधमथ पापगशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां यत्तदनु रघुनाथेन रचितं
शुभं चुङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमान् चतुर्वर्गप्राप्तौ प्रभवति सदा तस्य विजयम् प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणाम् प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणम् गतो मैत्र्यं पृथिवीसुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं ह्यमरगणभरताकृत इति नृणां वर्त्मात्मात्मो क्षिणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविन्निरतिशयमानन्दमजरं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात् पञ्चस्त्वेत्योढयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटा जवगतिः तुले मेषे यातो रचयति समानं दिननिशं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ते यं यश्वा अरुणविनियुक्ताः प्रमुदितास्त्रयीरूपं साक्षात् ददति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनोवागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुतायस्य पुरतश्चलन्ते नृत्यन्तो युतमुत्तरसेनानुगुणितं निबध्रन्ति नागारथमपि च नागायुतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविधमथ पापगशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां यत्तदनु रघुनाथेन रचितं शुभं चुङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमान् चतुर्वर्गप्राप्तौ प्रभवति सदा तस्य विजयम् प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणाम् प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणम् गतो मैत्र्यं पृथिवीसुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये
निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं ह्यमरगण भरताकृत इति नृणां वर्त्मात्मात्मो क्षिणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविन्निरतिशयमानन्दमजरं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात् पञ्चस्त्वेत्योढयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटा जवगतिः तुले मेषे यातो रचयति समानं दिननिशं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ते यं यश्वा अरुणविनियुक्ताः प्रमुदितास्त्रयीरूपं साक्षात् ददति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनोवागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुतायस्य पुरतश्चलन्ते नृत्यन्तो युतमुत्तरसेनानुगुणितं निबध्नन्ति नागारथमपि च नागायुतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविधमथ पापगशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां यत्तदनु रघुनाथेन रचितं शुभं चुङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमांश् चतुर्वर्ग प्राप्तौ प्रभवति सदा तस्य विजयं प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणं गतो मैत्र्यं पृथिवीसुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं ह्यमरगण भरताकृत इति नृणां वर्त्मात्मात्मो क्षिणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविन्निरतिशयमानन्दमजरं
नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात् पञ्चस्त्वेत्योढयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटा जवगतिः तुलेमेषे यातो रचयति समानं दिननिशम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ते यं यश्वा अरुणविनियुक्ताः प्रमुदितास्त्रयीरूपं साक्षात् ददति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनोवागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुतायस्य पुरतश्चलन्ते नृत्यन्तो युतमुत्तरसेनानुगुणितं निबध्रन्ति नागारथमपि च नागायुतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविधमथ पापगशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां यत्तदनु रघुनाथेन रचितं शुभं चुङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमान् चतुर्वर्ग प्राप्तौ प्रभवति सदा तस्य विजयं प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणं गतो मैत्र्यं पृथिवीसुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं ह्यमरगण भरताकृत इति नृणां वर्त्मात्मात्मो क्षिणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविन्निरतिशयमानन्दमजरं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात् पञ्चस्त्वेत्योढयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटा जवगतिः तुलेमेषे यातो रचयति समानं दिननिशम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ते यं यश्वा अरुणविनियुक्ताः प्रमुदितास्त्रयीरूपं साक्षात् ददति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनोवागवसरो नमामि श्रीसूर्यं
तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुतायस्य पुरतश्चलन्ते नृत्यन्तो युतमुत्तरसेनानुगुणितं निबध्नन्ति नागारथमपि च नागायुतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविधमथ पापगशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां यत्तदनु रघुनाथेन रचितं शुभं चुङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमान् चतुर्वर्ग प्राप्तौ प्रभवति सदा तस्य विजयं प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणं गतो मैत्र्यं पृथिवीसुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं ह्यमरगणभरताकृत इति नृणां वर्त्मात्मात्मोक्षिणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविन्निरतिशयमानन्दमजरं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात् पञ्चस्त्वेत्योढयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटा जवगतिः तुले मेषे यातो रचयति समानं दिननिशं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ते यं यश्वा अरुणविनियुक्ताः प्रमुदितास्त्रयीरूपं साक्षात् ददति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनोवागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुतायस्य पुरतश्चलन्ते नृत्यन्तो युतमुत्तरसेनानुगुणितं निबध्नन्ति नागारथमपि च नागायुतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविधमथ पापगशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं
मतं शास्त्राणां यत्तदनु रघुनाथेन रचितं शुभं चुङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमान् चतुर्वर्गप्राप्तौ प्रभवति सदा तस्य विजयं प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणं गतो मैत्र्यं पृथिवीसुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं ह्यमरगणभरताकृत इति नृणां वर्त्मात्मात्मो क्षिणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविन्निरतिशयमानन्दमजरं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात् पञ्चस्त्वेत्योढयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटा जवगतिः तुले मेषे यातो रचयति समानं दिननिशं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ते यं यश्वा अरुणविनियुक्ताः प्रमुदितास्त्रयीरूपं साक्षात् ददति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनोवागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुतायस्य पुरतश्चलन्ते नृत्यन्तो युतमुत्तरसेनानुगुणितं निबध्नन्ति नागारथमपि च नागायुतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविधमथ पापगशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां यत्तदनु रघुनाथेन रचितं शुभं चुङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमान् चतुर्वर्गप्राप्तौ प्रभवति सदा तस्य विजयं प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणं गतो मैत्र्यं पृथिवीसुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे
बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं ह्यमरगणभरताकृत इति नृणां वर्त्मात्मात्मोक्षिणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविन्निरतिशयमानन्दमजरं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात् पञ्चस्त्वेत्योढयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटा जवगतिः तुले मेषे यातो रचयति समानं दिननिशं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ते यं यश्वा अरुणविनियुक्ताः प्रमुदितास्त्रयीरूपं साक्षात् ददति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनोवागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुतायस्य पुरतश्चलन्ते नृत्यन्तो युतमुत्तरसेनानुगुणितं निबध्रन्ति नागारथमपि च नागायुतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविधमथ पापगशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां यत्तदनु रघुनाथेन रचितं शुभं चुङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमान् चतुर्वर्ग प्राप्तौ प्रभवति सदा तस्य विजयं प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणं गतो मैत्र्यं पृथिवीसुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं ह्यमरगणभरताकृत इति नृणां वर्त्मात्मात्मोक्षिणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान्
स्वयं शुद्धं संविन्निरतिशयमानन्दमजरम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात् पञ्चस्त्वेत्योढयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटा जवगतिः तुले मेषे यातो रचयति समानं दिननिशम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ते यं यश्वा अरुणविनियुक्ताः प्रमुदितास्त्रयीरूपं साक्षात् ददति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनोवागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुतायस्य पुरतश्चलन्ते नृत्यन्तो युतमुत्तरसेनानुगुणितं निबध्नन्ति नागारथमपि च नागायुतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविधमथ पापगशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां यत्तदनु रघुनाथेन रचितं शुभं चुङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमान् चतुर्वर्ग प्राप्तौ प्रभवति सदा तस्य विजयं प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणं गतो मैत्र्यं पृथिवीसुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं ह्यमरगणभरताकृत इति नृणां वर्त्मात्मात्मोक्षिणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविन्निरतिशयमानन्दमजरं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात् पञ्चस्त्वेत्योढयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटा जवगतिः तुले मेषे यातो रचयति समानं दिननिशम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ते यं यश्वा अरुणविनियुक्ताः प्रमुदितास्त्रयीरूपं साक्षात् ददति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनोवागवसरो
नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुतायस्य पुरतः चलन्ते नृत्यन्तो युतमुत्तरसेनानुगुणितं निबध्रन्ति नागारथमपि च नागायुतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविधमथ पापगशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां यत्तदनु रघुनाथेन रचितं शुभं चुङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमान् चतुर्वर्गप्राप्तौ प्रभवति सदा तस्य विजयं प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणं गतो मैत्र्यं पृथिवीसुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं ह्यमरगणभरताकृत इति नृणां वर्त्मात्मात्मो क्षीणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविन्निरतिशयमानन्दमजरं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात् पञ्चस्त्वेत्योढयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटा जवगतिः तुले मेषे यातो रचयति समानं दिननिशं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ते यं यश्वा अरुणविनियुक्ताः प्रमुदितास्त्रयीरूपं साक्षात् ददति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनोवागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुतायस्य पुरतः चलन्ते नृत्यन्तो युतमुत्तरसेनानुगुणितं निबध्रन्ति नागारथमपि च नागायुतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविधमथ पापगशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं
मतं शास्त्राणां यत्तदनु रघुनाथेन रचितं शुभं चुङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमान् चतुर्वर्ग प्राप्तौ प्रभवति सदा तस्य विजयम् प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणाम् प्रवर्ते द्वै चेतो गतिरपि च शीतापहरणम् गतो मैत्र्यं पृथिवीसुरकुलपतेर्यश्च तमहम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं ह्यमरगणभरताकृत इति नृणां वर्त्मात्मात्मोक्षिणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविन्निरतिशयमानन्दमजरं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात् पञ्चस्त्वेत्योढयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटा जवगतिः तुले मेषे यातो रचयति समानं दिननिशम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ते यं यश्वा अरुणविनियुक्ताः प्रमुदितास्त्रयीरूपं साक्षात् ददति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनोवागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुतायस्य पुरतश्चलन्ते नृत्यन्तो युतमुत्तरसेनानुगुणितं निबध्नन्ति नागारथमपि च नागायुतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्य दिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजो राशिं त्रिविधमथ पापगशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां यत्तदनु रघुनाथेन रचितं शुभं चुङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमान् चतुर्वर्ग प्राप्तौ प्रभवति सदा तस्य विजयम् प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणाम् प्रवर्ते द्वै चेतो गतिरपि च शीतापहरणम् गतो मैत्र्यं पृथिवीसुरकुलपतेर्यश्च तमहम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे
बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं ह्यमरगणभरताकृत इति नृणां वर्त्मात्मात्मो क्षीणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविन्निरतिशयमानन्दमजरं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात् पञ्चस्त्वेत्योढयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटा जवगतिः तुले मेषे यातो रचयति समानं दिननिशं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ते यं यश्वा अरुणविनियुक्ताः प्रमुदितास्त्रयीरूपं साक्षात् ददति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनोवागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुतायस्य पुरतश्चलन्ते नृत्यन्तो युतमुत्तरसेनानुगुणितं निबध्नन्ति नागारथमपि च नागायुतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविधमथ पापगशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां यत्तदनु रघुनाथेन रचितं शुभं चुङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमांश् चतुर्वर्ग प्राप्तौ प्रभवति सदा तस्य विजयम्।